श्री दत्तात्रेय द्वादशनामस्तोत्रम्। अस्य श्री दत्तात्रेय द्वादशनामस्तोत्रमन्त्रस्य परमहंस ऋषिः श्री दत्तात्रेय परमात्मा देवता अनुष्ठुप्छन्दः सकलकामनासिद्ध्यर्थे जपे विनियोगः। प्रथमस्तु महायोगी, द्वितीयः प्रभुरीश्वरः, तृतीयश्च त्रिमूर्तिश्च, चतुर्थो ज्ञानसागरः, पंचमो ज्ञानविज्ञानं, षष्ठः स्यात् सर्वमङ्गलं, सप्तमो पुण्डरीकाक्षो, अष्टमो देववल्लभः, नवमो नन्ददेवेशो, दशमो आनन्ददायकः, एकादशो महारुद्रो, द्वादशो करुणाकरः। एतानि द्वादशनामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः परः। क्षयोपस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे, गिरे गुहान्तरेरण्ये व्याघ्रचोरभयादिषु, आवर्तने सहस्रेषु लभते वाञ्छितं फलम्। त्रिकाले यः पठेत् नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यदा सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगात् मुच्यते। पुत्रो लभते पुत्रं, दरिद्रो लभते धनम्, भार्यो लभते भार्यां, सुखार्थी लभते सुखम्। उच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत् इति श्री दत्तात्रेय द्वादशनामस्तोत्रम्।